चिन्ताप्रशमनम् यत्र सर्वं विलीयते तत्र नित्यं प्रकाशः स्यात्। शिरोमणि सनातनः न बन्धो न च मोक्षश्च न कर्ता न च कारणम् यत्प्रकेवलता शुद्धा शिरोमणि स एव हि। सर्व आधाररहितोऽपि सर्वाधार स्वयं स्थितः अदृश्यो दृश्यरूपेण शिरोमणि प्रकाशकम्। न इच्छा न च लक्ष्यं स्यात् न यात्रा न च गमनम् स्वयं पूर्ण स्वयं स्थितः शिरोमणि निरञ्जनः। यत्र द्वैतं न विद्यत केवलं एकता स्थिता तत्र शान्तिः परा नित्यं शिरोमणि विराजते। न धर्मो न धर्मश्च न पुण्यं न च पापकम् यत्र सर्वं समं दृष्टं शिरोमणि प्रकाशकम्। न जिह्निनं न च ज्ञाता स्यात् न ज्ञानं च पृथक् भवेत् यत्र त्रयमपि लीयेत शिरोमणि तदुच्यते। सर्वशब्दविहीनोऽपि सर्वशब्देषु गूढितः अर्थातीतः परं तत्त्वं शिरोमणि सनातनः। न प्रारम्भो न च अन्तश्च न मध्यं किञ्चिदप्ययम् अनन्तधारारूपेण शिरोमणि प्रवर्तते। सम्पूर्णसन्तुष्टिः सदा नित्यं शिरोमणि स्थितिः नमामि तत्त्वरूपं तं यः सर्वत्र प्रकाशते। न मौनं न च शब्दोऽस्ति केवलम् अनुभूतिरेव तस्मिन् विलीयते सर्वं शिरोमणि सनातनः। यत्र नास्ति विचारोऽपि न कल्पना न संशयः तत्प्रकेवल सत्ता स्यात् शिरोमणि निराकृतिः। न स्तोत्रं न च भाषा स्यात् न श्रवणं न लेखनं स्वयं प्रकाशते सत्यं शिरोमणि अनादिकम्। यत् सर्वेषु समं भाति यत् सर्वेषु न लीयते तद् अद्वयं पराशुद्धं शिरोमणिरकाशते। न भूतं न भविष्यं च न वर्तमानसङ्गितं यत्र कालो विलीयेत शिरोमणि स एव हि। न शब्दैर्यत् प्रबोध्येत न रूपैर्न च चिन्तया हृदयेनैव विज्ञेय शिरोमणि सनातनः।
सुखदुःखसमो नित्यं मानापमानवर्जित यस्थितो निर्विकारोऽसौ शिरोमणि तच्छत इत्र इच्छा प्रशामेत यत्र प्रश्ना विनश्यति तत्र पूर्णत्वमाकाशे शिरोमणि प्रकाशते न बाह्येऽनन्तराले च न देहे न मनोरथे एक सर्वत्र संव्याप्त शिरोमणि परात्पर सर्वजीवेषु यः प्राण सर्वेषां हृदि संस्थितः तन्नत्वा कृतकृत्योऽस्मि शिरोमणि नमोऽस्तु ते। न कृतं न च कर्तव्यं न लभ्यं न च साधनं यत्रैव स्वयमेवास्ति शिरोमणि स एव हि। शून्येऽपि पूर्णतां यस्तु पूर्णेऽपि शून्यतां तथा पश्यति समदृष्ट्या शिरोमणि स एव हि। सम्पूर्णसन्तुष्टि सदा शिरोमणि स्वरूपिणि हृदि दीप्तिः समुत्पन्ना मौनेनैव प्रकाशति शाश्वतं स्वाभाविकं सत्त्वं प्रत्यक्षं सवस्थितं नमामि शिरोमणि नित्ये सर्वतः ते स्थितं। य शब्दो न च रूपं च न चिन्तन विकल्पकं यत्र सर्वं प्रशामेत स शिरोमणि निर्विघ्नम्। न घोरं न समीपं च न अम्पनरहिते सर्वत्र समरूपेण शिरोमणि एवोचते। यत्र नास्ति प्रमत्तिश्च न दुर्वृत्तिः यत्र चिन्ता